यदा धातुः उपसर्गयुक्तः भवति तदा क्त्वप्रत्ययस्य स्थाने ल्यप् आदेशः भवति। उदाहरणार्थं रामः गृहम् आगच्छति, रामः भोजनं करोति। अत्र पूर्वतनवाक्ये गम् धातुः आ इति उपसर्गयुक्तः अस्ति। आ योग गम् आगच्छति, अतः अत्र ल्यप् आदेशः भवति। आ योग गच्छति, योग ल्यप् आगत्य इति भवति। अतः रामः गृहम् आगत्य भोजनं करोति इति वाक्यं भवति। परिहरति, परि योग हरति योग ल्यप्, परिहृत्य। प्रक्षालयति, प्र योग क्षालयति योग ल्यप्, प्रक्षाल्य। आनयति, आ योग नयति योग ल्यप्, आनीय। संयोग अर्पयति योग ल्यप्, समर्प्य। ल्यबन्तं पदमपि अव्ययमेव। माता क्षीरम् उष्णीकृत्य ददाति, बालकः उपविश्य लिखति। अरण्ये सीता सर्वदा रामम् अनुसृत्य गच्छति स्म। कर्मकरी वस्त्राणि प्रक्षाल्य गतवती।